पाठ्यते तत्र शुक्रं नामकं कृष्णं नामकम् इति मया पूर्वम् उक्तं तत्र सायणाचार्यैः सुभाष्ये उक्तं शुक्रं कृष्णमिति द्वेधा तत्कृष्णं तैत्तिरीयकं मन्त्रब्राह्मणसङ्कीर्णं कृष्णमित्यभिधीयते व्यवस्थितप्रकरणं तच्छुक्रमिति ईर्यते इति मन्त्राणाम् आनुपूर्विक्रमेण कृष्णयुजाध्ययनक्रमेण मध्ये मध्ये ब्राह्मणवाक्यमपि भवति एक यागमध्ये मध्ये मन्त्रमध्ये अपयागस्य मन्त्रः तत्र पठ्यते कृष्णयजुर्वेदः कुतः तत्र वैशम्पायनशिष्यैः तत्र यदि अग्निगणरूपेण यदि तत् त्यक्तं तत् त्यक्तत्वात् सर्वमपि कलुषितम् अभूत् तस्मात् कृष्ण इति तस्य नाम कृष्ण इति कल्पु इति अर्थः नास्ति शुक्रस्य यावत् व्यवस्थितप्रकरणं विषयित्वा इति आरब्धे सति क्रमशः तत्र तत्र याग अनुष्ठानक्रमेणैव किञ्चिदपि भेदो नास्ति तद्वत् उच्यते बुद्धिमालिन्यहेतुत्वात् कृष्णमादीयते किमिदम् अस्मिन् यागे मन्त्रान्तरम् उच्यते अस्मिन् यागान्तरमन्त्रः उच्यते किमिति व्यामोहः भवति कृष्णनिर्वेदे शुक्रे तावत् तादृशव्यामोहः न भवेत् कुतः आनुपूर्वे क्रमशः तत्र याग समाप्य समाप्त अनन्तरमेव अवशिष्ट अडितय द्वितीययागस्य मन्त्रप्रारम्भः वर्तते तस्मात् श्रोतॄणां बुद्धिः नैर्मल्यं भवति बुद्धिर्नैर्मल्यहेतुत्वात् तच्छुक्रम् इति सायणाचार्यभाष्ये वर्तते इति शुक्रे कृष्णयजुर्भेदः अपरस्य विषये यदि पृष्टं किल इति मन्त्रस्य पदानाम् आनुभूय पदे पदे उच्चारणत्वात् किं फलमिति तर्हि मन्त्रस्य पदे पदे उच्चारणात् तस्य शक्त्यधिकं भवति तस्मात् जटाघनादिकं सर्वत्र पौरुषेयमपि जटाघनादिक अध्ययनपरम्परायां वर्तते इति समाधानम्।